ज्योतिः वै गायत्री गौः त्रिष्टुक आयुः जगति यत् एते स्तोमाः भवन्ति देवयानेन त्रिदेवयानेन एव तत् पथायन्ति समानं साम भवति देवलोक इति देवलोकः वै साम देवलोकादिति देवलोकात् एवान्नायन्ति अन्या इत्यन्याः अन्याः ऋचः भवन्ति मनुष्यलोक इति मनुष्यलोकः वै ऋचः मनुष्यलोकादिति मनुष्यलोकात् एव अन्यमन्यमित्यन्यम् अन्यं देवलोकमिति देवलोकम् अभ्यारोहन्त इत्यभिरोहन्तः यन्ति अभिभक्त इत्यभिभक्तः ब्रह्म साममिति ब्रह्म सामं भवति सुवर्गस्येति सुवहागस्य लोकस्य अभिवृद्ध्या इत्यभिवृद्ध्यै अभिजिदित्यभिजित् भवति वर्गस्येति सुवहागस्य लोकस्य अभिजिद्ध्या इत्यभिजिद्यै विश्वजिदिति विश्वाजित् भवति विश्वस्य मासि मासीति मासि मासि पृष्ठानि उपेति यन्ति मासि मासीति मासि मासि अधिग्राह्यायते राज्याः विष्यन्ते मासि मासीति मासि मासि एव वीर्यं ददति मासां प्रतिष्ठित्या इति प्रतिष्ठित्यै उपरिष्टात् मासां पृष्ठानि उपेति यन्ति तस्मात् उपरिष्टात् ओषधयः फलं गृह्णन्ति कामः वै एतत् सत्रम् आतता शृङ्गाः सतीः शृङ्गानि दिशा सन्ति दशमासाः निषण्णा इति निषण्णाः आसन् अथ शृङ्गानि अजायन्त ताः अब्रुवन् अरात् स्मा उदिते तिष्ठाम अवेति तं कामम् अरुत्स्महि येन